ओम श्री गुरुभ्यो नमः। हरि ओम नेत्राजन्यः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मध्वाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः हनुमताय नमः पुरुषोत्तमाय नमः अवधूताय नमः नारसिंहाय नमस्काराय नमः जनार्दनाय नमः उपेन्द्राय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तु भवद्भिः ये देवं बालकाः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यं ओम दक्षवज्ररेण्यं भगवो देवस्य धीमहि धियो यो नः ततोऽव्य आदोमा ज्योतिरसं ब्रह्मकोर्वस्त्रं श्रीभगवदाग्नेया भगवत्रेतम् श्रेयसपरे द्वितीयमुहूर्ते श्रीमहाविष्णुराज्ञेया प्रवर्तमानस्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महाद्योर्मध्यदेशे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानः श्री शुभकृत्नामसंवत्सरे शुभपक्षे शुभऋतौ शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विजयजनविशिष्टायामस्यां शुभऋतौ यजमानस्य गोत्रस्य नामस्य गोत्रं अक्षन्तलगोत्रस्य राजनरसिंहनामस्य पद्मानामस्य नरसिंहरावनामस्य ज्योतिर्मयनामस्य शेखरनामस्य भवानीनामस्य दैविकसायनामस्य सह कुटुम्बानां श्री भगवदाग्नेया भगवत्प्रीत्यर्थं पशुपुनोटिगोत्रस्य स्वामीनन्दस्य सरोजादेवीनन्दस्य विवाहदिने पोचम्बदेवता अनुग्रहकटाक्षसिद्धिरस्तु। आत्रेयगोत्रस्य कृष्णमूर्तिनन्दस्य सुन्दरीनन्दस्य विवाहदिने पोचम्बदेवता अनुग्रहकटाक्षसिद्धिरस्तु। चेरुकुनोलगोत्रस्य निखिलानन्दस्य जन्मदिनसमये पोचम्बदेवतानुग्रहकटाक्षसिद्धिरस्तु। आत्रेयगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिनन्दस्य सत्यबालसुन्दरनन्दस्य विवाहदिने पोचम्बदेवतानुग्रहकटाक्षसिद्धिरस्तु। आत्रेयगोत्रस्य अशुतसुब्बारावनन्दस्य हरिप्रियानन्दस्य वृषकुटुम्बानां बालकुलगोत्रस्य वेङ्कटरमणारेड्डनन्दस्य श्रीदेवीनन्दस्य साई मनस्विनन्दस्य साई मनोज्ञानन्दस्य सहकुटुम्बानां सांख्यानन्दगोत्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य वेङ्कटश्रवन्तीनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां सात्विकं सहकुटुम्बानां कश्यपपुत्रस्य मुकेशेजीनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य फणिरानन्दस्य वेङ्कटेशुनन्दस्य वेङ्कटश्रीकान्तस्य सहकुटुम्बानां पशुपतिनगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सूर्यतेजनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां विजयकुलगोत्रस्य गान्धीनन्दस्य नीतुनन्दस्य निधेश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य रत्विकनन्दस्य सायरक्षितानन्दस्य सहकुटुम्बानां निर्गुणगोत्रस्य रवीन्द्रनाथरेड्डनन्दस्य सुभाषरेड्डनन्दस्य निहारिकारेड्डनन्दस्य कार्तिकारेड्डनन्दस्य रामसुब्बारेड्डनन्दस्य नागलक्ष्मीनन्दस्य सहकुटुम्बानां मृगुनगोत्रस्य कोटेश्वररावनन्दस्य शेषकुमारीनन्दस्य वेङ्कटशैलमहर्षितानन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य श्रीकानन्दस्य सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनाथेशनन्दस्य सहकुटुम्बानां सूर्यगणगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसाद श्रीनिवास बालाजी कलावतनं सहकुटुम्बानां नरेन्द्रगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणीनन्दस्य सृजनवर्मानन्दस्य लक्ष्मीश्रुतिनमयनं ऋषीनं सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजानन्दस्य शिल्पानन्दस्य धियानां अर्जुनं सहकुटुम्बानां राजनगोत्रस्य
श्रीकल्याणनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवनन्दः ब्रह्मन् नेमलभद्रस्य अश्विनीनन्दस्य पावनीनन्दस्य केन्द्रनन्दस्य रेयाञ्चनन्दः ब्रह्मन् नागरभद्रस्य श्रीनिवासमूर्तिनन्दस्य श्रीदानवीनन्दस्य सौम्यश्रीनन्दस्य हसितश्रीदानन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेशानन्दस्य मञ्जुलानन्दस्य लक्ष्मीप्रसन्ननन्दं सहकुटुम्बं निन्दमहाराजगोत्रस्य विनोदनन्दस्य निधनं सहकुटुम्बानां बैडिपालगोत्रस्य महेश्वररावनन्दस्य लक्ष्मीप्रसन्ननं चरवेलं ज्ञानदीपं सहकुटुम्बं रेड्डगोत्रस्य नवीनरेड्डनन्दस्य स्वप्नारेड्डनन्दस्य धन्वेन्द्रेड्डनन्दस्य जाश्रितारेड्डं सहकुटुम्बं लोहितगोत्रस्य कुमारभरतनन्दस्य सरितानन्दस्य नागसाई अभिषेकरामनन्दस्य सहकुटुम्बं हरितगोत्रस्य कामेश्वररावनन्दस्य सुब्बलक्ष्मीनन्दस्य रघुरामनं सहकुटुम्बं पशुपतिरेड्डिगोत्रस्य संजय मुद्राजनन्दस्य मोनिनन्दस्य निलेश्वरं सहकुटुम्बानां पालकायगोत्रस्य विनायकरावनन्दस्य सहकुटुम्बं मधुरिकागोत्रस्य ABRSK तेजानन्दस्य सौम्यनं सहकुटुम्बं कौण्डिन्यगोत्रस्य वेङ्कटकृष्णपरिञ्जनन्दस्य जनि विजयकुसुमकुमारनन्दस्य विष्णुतेज कार्तिकनन्दस्य सहकुटुम्बानां गौतमशिवगोत्रस्य गोपालाचार्यनन्दस्य सत्यादिनन्दस्य यामिनीनन्दस्य धामिनीनन्दस्य सहकुटुम्बानां गौतमशिवगोत्रस्य कृष्णमाचार्यनन्दस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य सहकुटुम्बानां ब्रह्मऋषिगोत्रस्य अमरदीपनन्दस्य कल्याणीनन्दस्य अक्षितलक्ष्मीनन्दस्य ऋतिकानन्दस्य सहकुटुम्बानां सुपर्णसुगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां तिरुगुणलगोत्रस्य महिपालरेड्डनन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानं सहकुटुम्बानां रामरेड्डगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनं सहकुटुम्बानां उपवनस्य गोत्रस्य वंशीकृष्णानन्दस्य हेमदानन्दस्य सहकुटुम्बानां अपवनस्य गोत्रस्य वैतृत्यमहर्षिगोत्रस्य विजयकुमारनन्दस्य कल्याणीनन्दस्य विष्णुवर्णिकानन्दस्य युवनचैत्यानन्दस्य सहकुटुम्बानां विपरीतगोत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवनन्दस्य सहकुटुम्बानां अक्षितगोत्रस्य भानुशङ्करनायडुनन्दस्य अनितानायडुनन्दस्य रवि आनन्दनायडुनन्दस्य अनितानायडुनन्दस्य सहकुटुम्बानां पैडिपालगोत्रस्य बाहुवरनन्दस्य शिवकुमारीनन्दस्य कृष्णगिरिनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमाधुरीनन्दस्य कियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनन्दस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनन्दस्य श्रावणनन्दस्य रेयाञ्चनन्दस्य सहकुटुम्बानां शिवगोत्रस्य शङ्करराजुनन्दस्य शैलधरम् ओङ्कारं शिवाजिनन्दस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररावनन्दस्य सत्यवतीनन्दस्य लोकेशनन्दस्य नन्दितानन्दस्य गुरुशरणनन्दस्य विजयानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य निर्गुणनिर्गुणनन्दस्य सहकुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तिनं कर्णश्रीनं सहकुटुम्बानां जलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किरणं सामिनं सहकुटुम्बानां दक्षिणमहामुनिगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतराणं सुवर्णं संप्रदायं जरितानं सहकुटुम्बानां भारतीयगोत्रस्य साम्बशिवदीपकं शरदानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनं सहकुटुम्बानां चन्द्रकुलगोत्रस्य सन्तोषकुमार दयितनन्दस्य वेङ्कटरामनन्दस्य पद्मावतीनन्दस्य वासन्तीनन्दस्य बालमहेश्वरं सहकुटुम्बानां सुगन्धगोत्रस्य दयानन्दयादवनन्दस्य वरलक्ष्मीनन्दस्य बालेशनन्दनन्दस्य नागराजयादवनन्दस्य सहकुटुम्बानां फल्गुनगोत्रस्य विश्वनाथनन्दस्य स्वरूपानन्दस्य प्रेमनन्दस्य स्वप्नानन्दस्य नागचन्द्रनन्दस्य नितिनन्दस्य सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसादरेड्डं ज्योतिरेन्द्रप्रसादरेड्डं विनिप्रसादरेड्डं सहकुटुम्बानां भरतरामगोत्रस्य जयकुमारं नतदिनं मारुद्राणं आर्यनं सहकुटुम्बानां गार्गीयगोत्रस्य संध्याराणीनन्दस्य रविनन्दस्य भास्करं सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रगोनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौडं सहकुटुम्बानां मनोहरगोत्रस्य अच्युतरेड्डनन्दस्य पद्मानन्दस्य राजेश्वरं नम्रतानं सहकुटुम्बानां नागेन्द्रमहाराजगोत्रस्य रञ्जितकुमारनन्दस्य मनीषं रेणुकानं धीर्नं द्रौणं गौतमकुमारनं सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बलक्ष्मीनन्दस्य यशवन्त वेङ्कटसाईकुमारनन्दस्य श्यामिका गौरप्रियनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेशनन्दस्य श्रीलक्ष्मी अभिज्ञानं नवीनं श्रीलक्ष्मणं सहकुटुम्बानां सुवर्णसुभद्रस्य अग्निमित्रानन्दस्य श्रुतिनन्दस्य सरसं ज्ञानस्य दत्तमालनं सहकुटुम्बानां मधुर्नवलभद्रस्य
हरीश रेड्डी नंदिस्य श्रवंती नंदिस्य मन्वित रेड्डन सहगुणमनं मधुवनलभद्रस्य सुधाकर रेड्डन स्वरूपानंदं सहगुणमनं भरतभद्रस्य वेंकटेश्वरनं लक्ष्मीनंदिस्य वेंकटसाई चैतन्यनं सहगुणमनं वैभवभद्रस्य कुमारबाबुनंदिस्य प्रशांतिनंदिस्य विजय कुमारनंदिस्य वेंकटरमणं आनंदमनं सहगुणमनं ऐडी बालभद्रस्य वारेन्द्ररेड्डनंदिस्य लिंगारेड्डनंदिस्य मधुमतीनंदिस्य विजयभास्करेड्डनंदिस्य हरिप्रियानंदिस्य तन्वीरेड्डनंदिस्य मन्वीरेड्डन सहगुणमनं मैनोलभद्रस्य माधवनं सहगुणमनं रेजलभद्रस्य राघवेश्वररावनंदिस्य रमादेवीनंदिस्य रविकृष्णनंदिस्य जयादेवीनंदिस्य सहगुणमनं रेजलभद्रस्य तन्वीनागसागेशनं सहगुणमनं अमिडिचक्रभद्रस्य वेणुवादनंदिस्य मोहिनीजन नित्यसायितं सहगुणमनं कौंडिन्यभद्रस्य अभिनंदिस्य अग्नवतिनंदिस्य वासंतिनंदिस्य बालमहेश्वरं सहगुणमनं अक्षन्द्रभद्रस्य भिक्षुवतिनंदिस्य सत्यम्मानंदिस्य साईकुमारनंदिस्य श्यामकुमारनंदिस्य स्वातिनंदिस्य सहगुणमनं सूर्यभद्रस्य बच्चु राजेन्द्रनंदिस्य सुरेखानंदिस्य शिवरामकृष्णस्य श्रुतिनंदिस्य बालाजीप्रसादनं कलावतिनं सहगुणनंदिभद्रस्य वीरवेंकटसत्यनारायणवर्मनंदिस्य वाणीनंदिस्य सुधन्वर्मनंदिस्य लक्ष्मीश्रुतिनं मयानं ऋषिनं सहगुणमनं वसिष्ठभद्रस्य वेंकट सोमराजनंदिस्य शिल्पानं नियनं अर्जुनं सहगुणमनं पश्चिमेडिभद्रस्य संध्यामृगद्रनंदिस्य मोहनं विजयेश्वरस्य सहगुणमनं रेणुलभद्रस्य अश्विनजनंदिस्य पावनं टेन्द्रं नियनं सहगुणमनं कश्यपगोत्रस्य मुकेशेनं स्वर्णं विकासं अंशेनं सहगुणमनं रामानुजभद्रस्य संदीपनंदिस्य श्रावणनंदिस्य श्रीयांकनं सहगुणमनं भाषणवरमरिभद्रस्य नागराजनंदिस्य श्रीलतानंदिस्य शिवकुमारनंदिस्य सहगुणमनं निधनपरभद्रस्य ईश्वररावनंदिस्य सत्यवतीनंदिस्य लोकेशनंदिस्य नंदितानंदिस्य गुरुचरणनंदिस्य मिहिरानंदिस्य ईश्वरनंदिस्य श्रीलतानंदिस्य निखिलानंदिस्य निखितानंदिस्य गांधीनंदिस्य नीतनंदिस्य विजयश्रीनंदिस्य सहगुणमनं आत्रेयभद्रस्य सूर्यनारायणमूर्तिनंदिस्य करुणाश्रीनं सहगुणमनं कौंडिन्यभद्रस्य कनकराजुनंदिस्य सीतानंदिस्य ऋत्विकनं साईरक्षितनं सहगुणमनं नीलकरभद्रस्य पवनकुमारनंदिस्य पद्मावती कृष्णनं साईनं सहगुणमनं दक्षिणमहाबलिभद्रस्य शंकरनंदिस्य लक्ष्मीदेवीनंदिस्य मनोहरनंदिस्य भगवतीनंदिस्य वीरानंदिस्य गौतमनं सहगुणमनं मार्कण्डेयभद्रस्य अच्युतरावनं सुवर्णं धर्मेजनं जयदानं सहगुणमनं भारतीयभद्रस्य साम्बचवनिकटनंदिस्य शैलजानंदिस्य रायणस्थितिनं प्रभादेवनं सहगुणमनं चन्द्रप्रभद्रस्य विजयकुमारनंदिस्य जयदानंदिस्य वेंकटरमणं सहगुणमनं नेरुळभद्रस्य रवीन्द्रनाथरेड्डनंदिस्य सुभाषं बिहारीकरणं कार्तिकरेड्डनंदिस्य रामसुब्बाई नागलक्ष्मणं सहगुणमनं भद्रस्य अशोककुमारं शारदानंदिस्य हरीशनंदिस्य विक्टोरियानंदियानं सीतानं सहगुणमनं भारतराजभद्रस्य रतनबालराजनंदिस्य संध्याराणीनंदिस्य ऐश्वर्यानंदिस्य अच्युतानंदिस्य कार्तिकेयराजनं सहगुणमनं धन्यदेवभद्रस्य शंकररावनंदिस्य शोभानंदिस्य शिवकुमारनंदिस्य राधिकानंदिस्य गायत्रीनंदिस्य महेशनंदिस्य श्रीयानं सहगुणमनं श्रीयानंदिस्य सहगुणमनं पुनर्नलभद्रस्य
कोटेश्वरराव नंदिस्य केशवकुमारी नंदिस्य वेंकटसाई नंदिस्य हर्षितानं सहगुणमानं गार्गीवत्रस्य संध्यागामिनंद भास्करं सहगुणमानं नर्जरामवत्रस्य देवकुमारं रथगुणं मारुतनं आर्यनं सहगुणमानं कौण्डिन्यवत्रस्य जयरामनंदिस्य रामीनंदिस्य अरुणकुमारं लिखितानंदिस्य हर्षवर्धनं सहगुणं चंद्रबालवत्रस्य हरिप्रसादनंदिस्य ज्योतिनंदिस्य जितेन्द्रप्रसादनंदिस्य लक्ष्मीनंदिस्य विनीप्रसादनं सहगुणमानं कौण्डिन्यवत्रस्य कुमरवत्रस्य अच्युतरेणस्य पद्मनंदिस्य राजेश रेड्डिनं नम्रतानं सहगुणमानं नागेंद्र महाराजवत्रस्य रंजित कुमार नंदिस्य मनीष नंदिस्य रेणुका नंदिस्य धीर नंदिस्य ध्रुव नंदिस्य गौतम कुमार सहगुणमानं गौतम शिवत्रस्य अनिकुमार सौजन्यनं वेंकटनागरतेशन सहगुणमानं जीवचौगत्रस्य जगन्मोहनराव नंदिस्य आवरणंदाई मानसनं भारतनं सहगुणं राजनागरस्य श्री कल्याण नंदिस्य सुधाराणी नंदिस्य श्री वैष्णवनं सहगुणमानं कर्गिगोत्रस्य अरुण कुमार नंदिस्य पपीतानं गुणाभ्यानं गुणवर्धनं सहगुणमानं कर्गिगोत्रस्य अनिल कुमार नंदिस्य सत्य सतानंदिस्य दीक्षानंदिस्य रंजितानं चंद्रकलानं सहगुणमानं कौण्डिन्यवत्रस्य वेणुपादराजनंदिस्य कृष्णकुमारनंदिस्य ऋषिकेशनंदिस्य मीनाक्षीनंदिस्य नवीननंदिस्य अदेगिरिनंदिस्य सहगुणमानं गणेशत्रपत्रस्य वेंकटेश्वरनंदिस्य लक्ष्मीनंदिस्य वेंकटसाई चैतन्यनं सहगुणमानं वेणुलवत्रस्य माधवेन सहगुणमानं महाबलेश्वरवत्रस्य रमेश कुमार नंदिस्य सुवर्णा नंदिस्य कार्तिक नंदिस्य सहगुणमानं ब्रह्मदलवत्रस्य कृष्णया नंदिस्य निर्मला नंदिस्य शिवारी नंदिस्य सहगुणमानं आत्रेयचगोत्रस्य आदित्य नंदिस्य निहारिकानं सहगुणं चैवल्लवत्रस्य श्रीधर रेड्डी नंदिस्य प्रसन्न लक्ष्मी नंदिस्य संतोष रेड्डी नंदिस्य दियेश रेड्डिनं सहगुणमानं कौशिकगोत्रस्य अलोक कुमार नंदिस्य संगीता कुमारी नंदिस्य हिमालिनं द्रियांशुनं सहगुणमानं पालकुलगोत्रस्य महेंद्र रेड्डिनं गीतानं ऋषिकरेड्डिनं सहगुणमानं पुणेरगोत्रस्य राजेंद्र नंदिस्य महेश नंदिस्य ओंकार नंदिस्य अर्चना नंदिस्य सहगुणमानं श्री भगवताग्नेय भगवद्रेचरदं प्रासंध्यांजलि देवी पोचमदेवता पूजांजकरिष्ये ओं ध्यानं महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचितसिंहासनार्थम् अक्षताञ्जलिं पादयोः वाक्यं समर्पयामि हस्तयोः पुष्पं समर्पयामि यज्ञोपवीतार्थम् अक्षता अलंकरणार्थं मक्षतां समर्पयामि ओं श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ओं विकृत्ये नमः विद्याय नमः श्रद्धाय नमः विभूत्ये नमः श्रद्धे नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः जय नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमः विभावत्ये नमः आदित्ये नमः नित्ये नमः दीप्त्याय नमः वसुधाय नमः वसुधारण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षे नमः लोकशोकविनाशिन्ये नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्याय नमः पद्मन्ये नमः पद्मनन्दिन्ये नमः पुण्यगन्धाय नमः उपधन्नाय नमः प्रसादाभिमुख्ये नमः प्रभाय नमः चंद्रवदनाय नमः चंद्राय नमः चंद्रसहोदर्ये नमः चतुर्भुजाय नमः इंदिराय नमः इंदुशीतलाय नमः आह्लादजन्ये नमः ऊष्ये नमः शिवाय नमः शिवगत्ये नमः सत्ये नमः कमलाय नमः विश्वजनन्ये नमः दारिद्र्यनाशिन्ये नमः प्रीतिपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रियै नमः भास्कर्ये नमः बिन्वलियाय नमः परारोहाय नमः लक्ष्मीन्याय नमः वसुन्धराय नमः दारांगाय नमः अरण्ये नमः हेममारण्ये नमः अनधाय
नीलाञ्जयगत्ये नमः सिद्धये नमः श्रीनसौम्याय नमः गपवेत्मकरानन्दाय नमः वरलक्ष्म्ये नमः वधुप्रदाय नमः हिरण्यपरागाराय नमः समुद्रदयाय नमः जयाय नमः मङ्गलादेव्यै नमः विष्णुवाक्यस्थलस्थिताय नमः नारायणसमाश्रिताय नमः गायत्रगन्धिन्ये नमः सर्वभद्रवारिण्ये नमः दुर्गाय नमः महाकाल्ये नमः ब्रह्मविष्णुदेवात्मजाय नमः विराज्यानुसम्बन्धाय नमः भुवनेश्वर्ये नमः नानाविध परिमलवस्त्रपुष्पपूजां समर्पयामि धूपम् ओम नमस्पति साक्षात् दीपन्दर्शय नैवेद्यमो भोर्भुवस्व अक्षमित्रवरेण्यं भर्गो देवस्य धीमहि यो यो नः प्रचोदयात् ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा आत्मनियन्त्रयामि ताम्बूलागम् अक्षतानि समर्पयामि कर्पूरनीराजनम् मैरिज डे तो बट्टा अక్కడ ఉంటానా బయట ఉంటాను ओम मंत्रोत्सवं राजाधिराजाय हृदयदायिने वयं वै श्रवणाय कुर्महे सवें कामाय वश्यन्ति कामेश्वरो वै श्रवणोद्दातु कुबेराय वै स्वनाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोगमः अन्तश्चरति भूतेषु गुहायां विश्वमदिषु ओम यज्ञस्वं वषट्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मस्वं प्रजापतिमनुतावा भोज्योतिरसमृतं ब्रह्मभूर्भुवस्वम् इदासर्वविद्यानां ईश्वरसर्वभूतानां ब्रह्माधिपति ब्रह्माधिपति ब्रह्मा शिवमे शिवं वेदस्य मंत्रपुष्पं समर्पयामि प्रदक्षिणं चेत् सरि प्रदक्षिणं चेत् प्रदक्षिणं यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्ष्यन्ते प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा अवसमव त्राहि मार्पया देवा शरणागतवत्सरान्यतां नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षत्री आवाहिद्योत प्रदक्षिणमस्कार शास्त्राङ्गनमस्कार अपराधनमस्कार पूजां समर्पयामि परमेश्वरी विपूर्ण या देवी परिपूर्ण तस्मन्या व्यावाहनवति षोडशोपचार पूजां समर्पयामि सवितरवरेण्यं भर्गो देवस्य धीमहि धियो यो नः